यं वै मञ्जूषा बुधजन विभूषा वरधरा लसद विद्रुवद व्याख्या निज सुमतिमाख्या पयति जा श्रुता विद्रुवद वृन्दै सुममिव मिलिन्दै रविरत्नं प्रसादात्ते भव्या कृतिरिव सुनव्या विजयते। इदानीं समय खलु मनुष्या इदानीं संस्कृतसाहित्यस्य किं तावत् महत्त्वम् इति नैव जानन्ति। अतएव एतादृश्यां परिस्थित्यां मानवानां कृते परमावश्यकं वर्तते यत् संस्कृतसाहित्यं कथं तस्य उद्भवः, कथं तस्य विकासः, कथं तस्य वैशिष्ट्यं, किञ्चित् तावत् वैशिष्ट्यम् इत्याकाङ्क्षायां मया प्रतिपाद्यते यत् संस्कृतसाहित्यं सर्वेषां साहित्यानां मूलं वर्तते। संस्कृतसाहित्यमन्तरा किमपि साहित्यं, कापि भाषा, किमपि वैशिष्ट्यं सर्वत्र सर्वस्मिन् समये नैव प्रतिपादयितुं शक्यते तावत् इत्यहं मन्ये। अतएव संस्कृतसाहित्यं विना न किमपि साहित्यं, न हि विश्वस्य किमपि साहित्यं, न हि किमपि विश्वस्य भाषा अवबोद्धुं शक्यते तावत्। अतएव संस्कृत एव साहित्यं सर्वेषां मूलं, संस्कृत एव साहित्यं सर्वेषां वैशिष्ट्यं, संस्कृत एव साहित्यं सर्वेषां तात्पर्यम् इत्यवगत्य अस्माभिः तावत् इदं वैशिष्ट्यं विलोक्य मया प्रतिपाद्यते, कथ्यते वा। अतः इयम् अस्मिन् संसारे ये खलु मानवाः विद्यन्ते तेषां समेषां मानवानां संस्कृतभाषा मन्तरा नैकिमपि वैशिष्ट्यं वक्तुं प्रतिपादयितुं शक्यते तावत् इति सर्वेषां साहित्यानां सर्वेषां विश्वस्य भाषाणां मूलं वर्तते। अतएव इयं तावत् वैशिष्ट्यं लोकाः न ज्ञास्यन्ति तावत् न किमपि वैशिष्ट्यं तत्र स्यात् इत्यहं मन्ये। अस्माकं तात्पर्यम् इदमेव वरीवर्ति यत् संस्कृतसाहित्यस्य व्याख्यातुं, संस्कृतसाहित्यस्य प्रतिपादयितुं, संस्कृतसाहित्यस्य तावत् वैशिष्ट्यं विलोकयितुं यदि तावत् शक्यते भवता, यदि जानन्ति तावत् भवता, तावत् कालपर्यन्तं संस्कृतसाहित्यम् अस्मिन् संसारे स्थास्यति। एवञ्च तत् प्रतिपादयति किं तावत् संस्कृतसाहित्यं, किं तावत् संस्कृतसाहित्यस्य वैशिष्ट्यं, किं तावत् संस्कृतसाहित्यस्य मूलम् इत्येव तात्पर्यम् अवगत्य अस्माकं प्रतिपाद्यते यत् यं वै मञ्जूषा बुधजनविभूषा वरधरा लसद विद्रुवद व्याख्या निज सुमतिमाख्या पयति जा श्रुता विद्रुवद वृन्दै सुममिव मिलिन्दै रविरत्नं प्रसादात्ते भव्या कृतिरिव सुनव्या विजयते। यदि तावत् संस्कृतसाहित्यस्य विकासः अस्मिन् संसारे न स्यात् तावत् कालपर्यन्तं न हि किमपि कस्यापि भाषायाः कस्यापि विषयस्य व्याख्यानं न भवितुमर्हति। अतएव अस्माकं प्रतिपादनस्य तात्पर्यम् इदमेवास्ति यत् विश्वसाहित्यस्य मूलं किमस्ति, तत्र संस्कृतसाहित्यमेव मूलं, संस्कृतसाहित्यस्य संस्कृतभाषायाः एव मूलं। तत्र समे विद्वांसः एतादृशं प्रतिपादयन्ति, एतादृशं कथयन्ति यत् इयं खलु भाषा संस्कृत विश्वभाषायाः मूलं वर्तते, विश्वभाषायाः मूलं संस्कृतसाहित्यं यदि न स्यात् तावत् कालपर्यन्तं न कापि भाषा न किमपि वैशिष्ट्यं कस्यापि भाषायाः न स्यात् इत्येव तात्पर्यमनुसृत्य समय खलु सर्वाणि शास्त्राणि सर्वेषु शास्त्रेषु इदमेव प्रतिपादितं वर्तते यत् अतएव अस्माभिः किं प्रतिपाद्यते
यत् संस्कृतसाहित्यस्य मूलं किं, संस्कृतभाषायाः मूलं किं, सर्वस्याः भाषायाः मूलं किम्, इदमेव तावत् मूलं यत् संस्कृतमेव। संस्कृतं यस्य भाषायाः संस्कारः वर्तते तदेव संस्कृतम्। अतः अस्मिन् भाषायाम्, अस्यां भाषायां, वेदभाषायाम् इदमेव प्रतिपादितं वैदिकसाहित्ये यत् किमर्थं वैदिकसाहित्यस्य प्रवृत्तिः सञ्जाता, इदमेव कारणं तत्र वर्तते। संस्कृतभाषायाः विकासः न स्यात् तर्हि कस्यापि भाषायाः विकासः नैव भवितुमर्हति। इदमेव तात्पर्यम् उद्देश्य तत्र लिखितं वर्तते यत् मण्डनमिश्रस्य भाषायाम् इदमेव तावत् वैशिष्ट्यं वर्तते। इदं संस्कृतभाषायाः वैशिष्ट्यं न स्यात् तावत्कालपर्यन्तं कस्यापि भाषायाः प्रवृत्तिः, कस्यापि भाषायाः उत्पत्तिः, कस्यापि भाषायाः विकासः कथमपि न स्यात्। अतः इदं तात्पर्यं समुद्दिश्य, इदमेव तात्पर्यम् उद्दिश्य यत् मण्डनमिश्रः, तत्र मण्डनमिश्रः संस्कृतभाषायाः मूलं प्रतिपादितं, संस्कृतभाषायाः विकासः प्रतिपादितं, संस्कृतभाषायाः विकासः तत्र वर्तते। यदि संस्कृतभाषायाः विकासः न स्यात् तर्हि कस्यापि भाषायाः नोत्पत्तिः, कस्यापि भाषायाः नैव विकासः, कस्यापि भाषायाः तस्य वैशिष्ट्यं न स्यात्। इदमेव तात्पर्यम् उद्दिश्य तत्र प्रतिपादितं संस्कृतसाहित्ये यत् इदं वैशिष्ट्यं संस्कृतभाषायां वैशिष्ट्यं समवलोक्य महोदयाः विद्वांसः इदं कथितं यत् किं तात्पर्यं संस्कृतसाहित्यस्य, किं तात्पर्यं संस्कृतभाषायाः, किम् उद्देश्यं संस्कृतभाषायाः। अनेन अस्माभिः विज्ञायते यत् संस्कृतभाषायाः सर्वस्याः भाषायाः विकासस्य तात्पर्यम् इदमेव वर्तते यत् संस्कृतभाषायाः विकासः अवश्यमेव कर्तव्यः। यावत्कालपर्यन्तं संस्कृतभाषायाः विकासः न स्यात् तावत्कालपर्यन्तं